सततयुक्तानां भजताम् प्रीतिपूर्वकम् ददामि बुद्धियोगं तम् येन मामुपयान्ति ते तेषाम् सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् ददामि बुद्धियोगम् तम् येन मा उपयान्ति ते तेषां सततयुक्तानाम् तेषां सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् भजताम् ददामि बुद्धियो गन्तम् ददामि बुद्धियो गन्तम् येन मामुपयान्ति ते येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियो गन्तं येन मामुपयान्ति ते ददामि बुद्धियोगन्त येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियो ये येन माम् उपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि ये गन्त मामुपयामि